येनाक्षरे समाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वदन्ति पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं मुच्यते। आरम्भं कुर्मः। अस्माकं सम्प्रति सूत्रं चलति उदीचा मातः स्थाने यकपूर्वायाः इति सूत्रं चलति। उदीचां मातः स्थाने यकपूर्वायाः इति सूत्रम्। तत्र यकपूर्वस्य स्त्रीप्रत्यय आकारस्य स्थाने यः अकारः तस्य कात् पूर्वस्य इत् वा स्यात् आपि परे इति सूत्रार्थः। य अनन्तरं क पूर्वस्य स्त्रीप्रत्यय आकारस्य स्थाने यः अकारः भवति तस्य कीदृशस्य तस्य कात् पूर्वस्य तस्य इत् वा स्यात् विकल्पेन इत् स्यात् आप परे इति सूत्रार्थः उक्तः। तर्हि आकारस्य कथम् अकारः भवति इति दर्शयितुं तत्र केणः इति ह्रस्वः इति तदनन्तरं आर्यका आरिका इति रूपद्वयं तत्र यपूर्वस्य उदाहरणं दत्तम्। आर्यका आर्यिका इति विकल्पेन इत्थं तत्र विकल्पम् इत्थपक्षे आर्यिका इति रूपम् इत्थु अभावपक्षे आर्यका इति रूपम्। एतावत् पर्यन्तं वयं ह्यः गतवर्गे वयं दृष्टवन्तः। तत्र म्यूट् करोति चेत् वरं तर्हि तत्र एतावत् इदानीं चर्चानन्तरं तत्र यकपूर्वायाः इति अस्ति। यकपूर्वायाः इति अस्ति इति कृत्वा तत्र यकारपूर्वस्य इदानीम् उक्तम्। इदानीं ककारपूर्वस्य उदाहरणं तत्र दत्तमस्ति। चटकका चटकिका इति उदाहरणं। तत्र चटकशब्दः इतः पूर्वम् अस्माभिः चर्चितः शब्दः चटकशब्दः। तत्र तस्मिन् विषये पुनः इदानीं प्रक्रिया वक्तव्या इति न दृश्यते। चटका इति शब्दः इतः पूर्वमपि अस्माभिः कृतं। चट कस्मिन् उदाहरणे अस्ति चटका इति? कुत्र आगतं तत्? प्रत्ययस्थात् कात् पूर्वस्य न क्षिपकादीनां च इति सूत्रसन्दर्भे वार्तिकसन्दर्भे अस्माभिः सः विषयः चर्चितः अस्ति। चटका इति शब्दः तत्र चटभेदने इति धातोः अयं शब्दः निष्पन्नः इति। तर्हि तेन कारणेन इदानीं तस्मिन् विषये तस्य प्रक्रिया विषये अधिकचर्चा न करणीया। तत्र केवलम् एवम् इतः अग्रे गच्छामः। तत्र चटका इति तु अस्ति एव। चटका इति पर्यन्तं वयं जानीमः। चटका इत्यस्मात् स्वार्थे तत्र किं भवति? स्वार्थिककप्रत्ययः भवति। तर्हि एवमस्ति चटका अनन्तरं क केणः इति सूत्रेण तत्र ह्रस्वः भवति। तर्हि चटकक इति भवति। राइट।
तस्मात् पुनः टाप् प्रत्ययः भवति। टाप् प्रत्ययः भवति स्त्रीत्वविषयां, तर्हि कथं रूपं भवति, कथं प्रातिपदिकं भवति? चटक का इति प्रातिपदिकं भवति। चटकका इति प्रातिपदिकं भवति। चटका इति तस्मात् स्वार्थे क प्रत्ययः, चटकाक तस्मात् केणः इति सूत्रेण ह्रस्वः भवति। तर्हि चटकक इति आकारस्य स्थाने यः अकारः भवति तस्य विकल्पेन इत्थं भवति अनेन। तर्हि ककारपूर्व अकारस्य उदाहरणम् एतत्। यदा एकपूर्वयोः इति उक्तमस्ति खलु, तर्हि एकपूर्वायाः, तर्हि तत्र एवं तत्र किं भवति, ककारस्य ककार उत्तर अकारः अथवा ककार पूर्व अकारः उभयतापि अस्ति। तत्र ककार उत्तरत्वमपि अस्ति, ककार पूर्वत्वमपि अस्ति। तर्हि तत्र किं भवति, विकल्पेन तत्र किं च विकल्पेन तत्र इत्वे चट की का इति भवति। चटकिका इति भवति। चटकिका इति एकं रूपं भवति, अपरं रूपं तु चटकका इति भवति इति। तस्मात् इति प्रातिपदिक, तस्मात् उभयतापि प्रातिपदिकसंज्ञा भवति। तस्मात् सुप्रत्यये लोपे चटकिका इति रूपं भवति। चटकिका एवं एवं समानमेव, तत्र भेदः नास्ति, तथापि एवं भवति। अथवा चटकका इति रूपसिद्धि। चटकका इत्यपि रूपमस्ति, चटकिका इत्यपि रूपमस्ति। कृपया म्यूट् कुर्वन्तु। अग्रे गच्छामः। तत्र इदानीं चटकका इति चटकिका इति उदाहरणद्वयं तत्र। तर्हि इदानीं उभयोरपि उदाहरणयोः विवरणं जातम्। इदानीं तत्र किं किम् अभवत्, यपूर्वस्य अकारस्यापि अभवत्, अनन्तरं कपूर्वस्य अकारस्यापि विवरणं जातम् इति उभयोः अपि विवरणं समाप्य वयम् अग्रे गच्छामः। तत्र पश्यतु, इदानीं दलप्रयोजनं प्रतिपादयति। आकारस्य स्थाने आतः इति अस्ति। तत्र आतः इति तत्र सूत्रे सूत्रार्थे पश्यतु, उदीचाम् आतः इति अस्ति। आतः स्थाने यः अकारः भवति, आकारस्य टाप्, तस्य स्थाने यः अकारः भवति तस्यैव किं भवति, इकारः भवति इति आतः इति अस्ति। आतः इति किमर्थम् इति, तर्हि तस्य आशयः एवमस्ति, यदा अन्य अकारस्य स्थाने किं न भवेत्, तत्र इत्थं न स्यात्। तदेव अहं ह्यः उक्तवान्। ह्यः अपि एतस्मिन् विषये अहं चर्चां कृतवान्। तत्र अयं विषयः अनुवादविषयः। ह्यः अपि एतस्मिन् विषये आतः इति वस्तुतः तत्र वक्तव्यमस्ति वा इति, अनन्तरं स्थाने इति, तस्मिन् विषयेपि अहं ह्यः चर्चां कृतवान्। स्थाने इति विषये अहं ह्यः चर्चां कृतवान्। तत्र स्थाने ग्रहणस्य कः लाभः इति। तर्हि आतः स्थाने यः अकारः इति अर्थः तत्र भवति। अनुवादविषये परिभाषा न उपतिष्ठते इत्यपि मया प्रतिपादितं ह्यः। विधौ परिभाषोपतिष्ठते न अनुवादे इति परिभाषा, किञ्चित् एकवारं स्मरतु। आतः इति किमर्थम् इति, तस्मिन् विषये आतः इति विषये प्रत्युदाहरणं दर्शयति। साङ्काशिका इति एकं प्रत्युदाहरणं तत्र दर्शयति। तत्र साङ्काशिका इति अस्ति। तत्र सङ्काशः नाम कश्चन। सङ्काशः इति कस्यचित् नाम, सङ्काशनामकः कश्चन, तेन निर्मिता नगरं साङ्काश्यम् इत्युच्यते। तद्धितशब्दः
तेन निर्मितम् इत्यर्थे तत्र सङ्काशेन निर्मितम् इत्यर्थे साङ्काश्य इति शब्दः तस्मात् सङ्काश्ये भव साङ्काश्ये भव इत्यर्थे तर्हि तत्र पश्यतु एकवारं भवन्तः अत्र द्रष्टुं शक्नोति पश्यतु कथं प्रक्रिया चलति इति एकवारं पूर्णम् अवगमनम् अनिवार्यं सङ्काशः सङ्काशेन निर्वृत्तं नगरं पश्यतु साङ्काश्यम् इति शब्दः प्रक्रियां यदि वयं न जानीमः चेत् तेन कोऽपि लाभः नास्ति तर्हि अतः स्थाने अकारः इति कथम् अवगन्तुं शक्नुमः तर्हि सङ्काशेन निर्वृत्तं नगरं साङ्काश्यं तत्र किं भवति सङ्काशशब्दात् ण्यप्रत्ययान्तः शब्दः सङ्काशशब्दात् ण्यप्रत्ययः तदनन्तरं पुनः तत्र साङ्काश्य इति भवति तर्हि साङ्काशशब्दात् पुनः तत्र भव इति अर्थे साङ्काशशब्दात् तत्र भव इत्यर्थे धन्वयोपथात् बुञ् इति बुञ् तस्य अकादेशः तत्र पुनः एकवारं प्रक्रियां दर्शयामि अहं तत्र किं किम् अस्ति एकवारं सङ्काशादिभ्यो ण्यः सङ्काशः इति शब्दः सङ्काशशब्दात् कः प्रत्ययः ण्यप्रत्ययः सङ्काशशब्दात् ण्यप्रत्ययः ण्यप्रत्ययः भवति चेत् एवं भवति तर्हि सङ्काशय यस्य इति तत्र अकारलोपः भवति इति कृत्वा तत्र पुनः किं भवति सङ्काश्य एकक्षणं मुद्रणे समयः भवति किञ्चित् सङ्काश्य इति भवति खलु सङ्काश्य इति शब्दस्य निष्पत्तिः भवति रैट् सङ्काश्य इति भवति सङ्काश्य इति तत्र ण्यप्रत्ययान्तः शब्दः तत्र पुनः तत्र भव इत्यर्थे तत्र किं भवति सङ्काश्ये भव इत्यर्थे तत्र आदिवृद्धिरपि अस्ति क्षम्यतां ण्य अस्ति खलु साङ्काश्य इति भवति तर्हि साङ्काश्य इति अस्ति साङ्काश्य इति स्थिते तत्र वस्तुतः वृद्धाच्छः इति सूत्रेण तत्र छप्रत्ययः भवितुम् अर्हति भवन्तः स्मरन्ति एतत् सर्वं वयं पठितवन्तः वृद्धाच्छः इति सूत्रेण तत्र तद्धितप्रकरणे पठितवन्तः छप्रत्ययः भवितुम् अर्हति परन्तु तं बाधित्वा धन्वयोपधात् वुञ् इति सूत्रम् इति वार्तिकमस्ति न वार्तिकमस्ति न सूत्रमेव अस्ति सूत्रमेव अस्ति तत्र पश्यतु इदानीम् अत्र सूत्रमस्ति अहं पुनः इदानीं पश्यतु धन्वयोपधात् वुञ् धन्वयोपधात् वुञ् इति सूत्रेण वुञ् प्रत्ययः भवति वुञ् प्रत्ययस्य अक आदेशः भवति तत्र किं भवति पुनरपि प्रक्रियां प्रति वयं गच्छामः तर्हि अत्र वुञ् प्रत्ययः तत्र भव इत्यर्थे इत्युक्ते सङ्काश्ये भव इत्यर्थे वुञ् प्रत्ययः भवति चेत् सङ्काशशब्दः तस्मात् वुञ् प्रत्ययस्य स्थाने अक आदेशः तर्हि अक इति भवति अनन्तरं पुनः किं भवति यस्य इति च इति सूत्रेण पुनः तत्र अकारस्य लोपः भवति चेत् सङ्काश्य अक इति भवति मिलित्वा किं भवति सङ्काश्यक इति भवति रैट्
इदानीम् अस्माकं पुरतः अयं शब्दः अस्ति संकाश्यक इति शब्दः अस्ति। अत्र पश्यतु, अत्र किञ्चित् अहं दर्शयामि एकक्षणम्। अत्र विषयः एषः एवम् अस्ति, संका अनन्तरं किमस्ति, श इति वर्णः अस्ति, तदनन्तरं य इति वर्णः अस्ति, तदनन्तरम् अ अस्ति, तदनन्तरं क अस्ति। अत्र स्त्रीत्व विवक्षा अस्ति, स्त्रीत्व विवक्षा अस्ति इति कृत्वा टाप् भवति, एवम् एवं भवति। अत्रापि टाप् भवति, एवम् एवं। रैट्। तर्हि अत्रापि अन्यलक्षणानि सन्ति। पश्यतु, निमित्तानि सन्ति। या पूर्वमस्ति, ककार पूर्ववर्ती अकारः अस्ति, यकार उत्तरवर्ती अकारः अर्थात् यकपूर्वत्वम् अस्ति, ककार पूर्वत्वम् अस्ति। तर्हि एतस्य आधारेण अत्र किं भवितुमर्हति, अत्र किं भवितुमर्हति, अत्र अकारस्य स्थाने इकारः भवितुमर्हति, विकल्पेन इकारः भवितुमर्हति, कारणम् अत्र नियमानुसारं। परन्तु आतः इति पदस्य प्रयोगेण आकारस्य स्थाने यः अकारः भवति तस्यैव इत्वं भवति। अत्र यः अकारः दृश्यते एषः अकारः आकारस्य स्थाने आगतः अकारः नास्ति। अयम् अकारः प्रत्ययस्थ अकारः। अयम् अकारः प्रत्ययस्थ अकारः अस्ति चेदपि तत्र किं नास्ति, ताप् प्रत्ययः आगतः, ताप् प्रत्ययस्य स्थाने आगतः अकारः तत्र नास्ति, कारणं सः लुप्तः। संकाश्य इति अक इति अस्ति, तत्र संकाश्य अक इति अस्ति। संकाश्य इति तत्र यः अकारः लुप्तः, तदनन्तरम् अक इति तत्र आगतः, तर्हि सः अकारः आतः अकारः नास्ति। तेन तत्र किं न भवति, सूत्रे आतः इति शब्दस्य प्रयोगेण, सूत्रे आतः इति शब्दस्य प्रयोगेण अत्रत्य अकारस्य इकारः विकल्पेन इकारः न भवति इति आतः इति पदस्य प्रयोजनं तत्र प्रतिपादितं। तदेव संकाश्ये भवा। तर्हि तत्र किं भवति, तर्हि अत्र प्रत्ययस्तात् कात् पूर्वस्य इति सूत्रेण तत्र नित्यम् इत्वं भवति, वैकल्पिकम् इत्वं न भवति। वैकल्पिकम् इत्वं न भवति इति कृत्वा तत्र किं भवति, तत्र नित्यम् इत्वं भवति, प्रत्ययस्तात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तेन किं रूपं भवति, एवं रूपं भवति। पश्यतु, सांकाश्य सांकाशिका इति भवति। सांकाशिका इति भवति, तत्र अकारस्य स्थाने इकारादेशः भवति, तर्हि एवं भवति। रैट्। सांकाशिका इति रूपं भवति, तत्र इति रूपसिद्धिः भवति। सांकाशिका इति तस्मासु प्रत्ययविसर्गे सांकाशिका इति। रैट्। अग्रे गच्छामः। इति एकः विषयः, आतः इति किमर्थम् इति तत्र प्रश्नः, तस्य उत्तरमुक्तं। संकाशे तदेव, आतः इति किं, संकाशे भवा, सांकाशिका इति अस्ति। तदनन्तरं पुनः अग्रिमः प्रश्नः, यक इति। यक इति किम् इति प्रश्नः। यकपूर्वायाः इति किमर्थम्, यकपूर्वायाः इति किमर्थम् इति प्रश्नः। तर्हि तस्य उत्तरमुक्तं, प्रत्युदाहरणं दर्शयति। अश्विका इति शब्दः, अश्विका इति शब्दः तस्य प्रत्युदाहरणरूपेण तत्र दर्शयति। अश्वा इति शब्दः, अश्वा इति शब्दात् तत्र किं भवति, कप्रत्ययः। अश्वा इति शब्दः तस्मात् कप्रत्ययः भवति। तत्र अश्वा शब्दः, अश्वा शब्दात् स्वार्थिक कप्रत्ययः। तत्र
अश्वा इति शब्दः कप् प्रत्ययः केणः इति सूत्रेण अकारस्य ह्रस्वः तत्र अश्वक इति भवति अश्वक इति भवति तत्र पुनः टाप् टाप् भवति चेत् अश्वका इति भवति अश्वका इति भवति तत्र पश्यतु अत्र आकारस्य स्थाने अकारः अस्ति अश्वका इति शब्दः अश्वका इति अस्ति तर्हि अश्व इत्यत्र यः अकारः अस्ति सः अतः ककारपूर्व अकारः कीदृशः अकारः अस्ति आतः स्थाने अकारः अस्ति आतः स्थाने अकारः अस्ति कारण अश्वा इति टाप् तदनन्तरं केणः इति सूत्रेण तस्य आकारस्य स्थाने अकारः आगतः अस्ति प्रत्ययस्थ ककारात् पूर्ववर्ती अपि अस्ति परन्तु तर्हि तत्र इत्त्वविकल्पः भवितुम् अर्हति परन्तु तत्र निमित्तं किम् एकं यकपूर्वत्वम् उक्तम् तत्र अश्वशब्दस्य अत्र अकारः ककारपूर्व अकारात् पूर्वं वकारः अस्ति अत्र वकारः अस्ति तत्र किमस्ति अ पश्यतु तत्र के वर्णाः सन्ति आ श इति अस्ति आ श व आ का इति अस्ति खलु तर्हि तत्र अकारात् पूर्वं वकारः अस्ति तत्र यकपूर्वायाः इति निर्देशेन तत्र अकारात् पूर्वं यकारो वा ककारो वा न इति कृत्वा तत्र किं न भवति अकारस्य वैकल्पिकम् इत्वं न भवति इति आशयः तत्र एतादृशं प्रत्युदाहरणमस्ति एतादृश अन्यरूपेषु अपि अस्माभिः द्रष्टव्यमस्ति तेन कारणेन अत्र किं भवति अत्र वकारपूर्वत्वमस्ति या अपि नास्ति क अपि नास्ति तर्हि यकपूर्वत्वं नास्ति इति कृत्वा तत्र किं नास्ति अकारस्य विकल्पेन इत्वं न भवति तत्र तु किं भवति नित्यम् इत्वं भवति नित्यम् इत्वं भवति चेत् तत्र किं रूपं भवति अश्विका इति रूपं भवति तद् भवन्तः जानन्ति अश्विका इति रूपं भवति नित्यम् इत्वं भवति अश्विका इति रूपं भवति तावदेव तस्मिन् विषये वक्तव्यमस्ति अग्रे गच्छामः इति तत्र दलप्रयोजनम् उक्तं कस्य शब्द कस्य यक इति किम् इति उक्तम् अश्विका इति तर्हि पुनः आकार विषये इतोपि अस्ति तत्र स्त्री प्रत्यय आकारस्य इति अस्ति सूत्रे वृत्तौ स्त्री प्रत्यय आकारस्य स्थाने किं भवति इति यः आकारः भवति तस्य विकल्पेन इत्वम् इत्यपि प्रतिपादितं तस्मिन् विषये इदानीं प्रतिपादयामि यदा आकारस्य अकारत्वं बहुत्र भवति भिन्नभिन्नसन्दर्भेषु भवति आकारस्य आकारः भवति आकारस्य अकारत्वं ह्रस्वत्वमपि भवति परन्तु यत्र यत्र आकारः भवति तत्र तत्र तस्य आकारे सति तत्र एवं इकारविकल्पः नास्ति इत्त्वविकल्पः न भवति केवलं स्त्री प्रत्यय आकारस्य स्थाने अकारः भवति तत्रैव अयम् इत्त्वविकल्पः अन्यत्र नास्ति तद्दर्शयितुम् एकं प्रत्युदाहरणं तत्र दर्शयति किमस्ति अज्ञाता शुभं याः इत्यर्थे शुभं यिका इति एकः प्रयोगः अज्ञाता शुभं याः इति अस्ति तत्र स्त्री प्रत्ययः तत्र एवमस्ति शुभम् इति मान्त अव्ययमस्ति तस्मात् उपपदरूपेण या धातु भवति तर्हि तत्र अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण तत्र विच् प्रत्ययः भवति कदाचित् तत्र स्यात् पश्यतु शुभमिति मान्तम् अव्ययम् तस्मिन् उपपदे या प्रापणे इति धातोः अन्येभ्योऽपि दृश्यते इति विच् प्रत्ययः भवति तत्र या इति भवति अनन्तरं विच् प्रत्ययः अपि भवतु अथवा किप् प्रत्ययः अपि भवतु
उभयत्रापि रूपं भवति। सर्वलोपि अस्ति, सर्वलोपि अस्ति सर्वलोपि अस्ति इति कृत्वा किं भवति? शुभं या इति शब्दः निष्पद्यते। तत्र कथं भवति? शुभं या इति, शुभं या इति शब्दः इति प्रातिपदिकं भवति। शुभं या इति प्रातिपदिकं। शुभं या इति प्रातिपदिकात् तत्र किं भवति? तत्र अज्ञातादि अर्थेषु अज्ञात शुभं या इत्यर्थे तत्र अर्थेषु कप्रत्ययः भवति। तर्हि एवं भवति, शुभं या क। तर्हि केणः इति सूत्रेण अत्रापि ह्रस्वः भवति। तर्हि शुभं य क इति भवति, शुभं य क इति भवति। तस्मात् टाप्। तर्हि शुभं यका इति शब्दः निष्पद्यते। अत्र पश्यतु, अत्र वयं पश्यामः चेत् सर्वविधलक्षणानि सन्ति, सर्वविधलक्षणानि सन्ति। तत्र किं किम् अस्ति? शुभम् इति अस्ति, अनन्तरं य अस्ति, अनन्तरं य अस्ति, अनन्तरं आ अस्ति, अनन्तरं का अस्ति। पश्यतु, अत्र सर्वविधलक्षणानि सन्ति। किमर्थं? तत्र एकया दृष्ट्या का, तस्मात् पूर्वः अकारः, या तस्य पूर्वमस्ति, अनन्तरम् अयम् अकारः कस्य स्थाने आगतः? अकारः आकारस्य स्थाने आगतः, अकारः आकारस्य स्थाने आगतः। परन्तु अत्र समस्या एषा अस्ति, अयम् आकारः कीदृशः नास्ति? स्त्री प्रत्ययस्थ आकारः नास्ति। शुभं या इत्यत्र या इति दीर्घः दृश्यते, आकारः दृश्यते, सः धातोः आकारः अस्ति, न तु आप् प्रत्ययस्य आकारः। अत्र स्त्री प्रत्ययस्थ आकारः इति निर्देशेन अत्र धातोः आकारस्य यत्र ह्रस्वः भवति तस्य इत्थं विकल्पः न भवति, तत्र न भवति इति तस्य आशयः। प्रत्ययस्थात् स्त्री प्रत्ययस्थात् स्त्री प्रत्ययस्थ आतः स्थाने यः अकारः भवति तस्यैव किं भवेत्? तस्यैव इकारः विकल्पेन भवति इति अयं नियमः अत्र। तेन कारणेन अत्र शुभं या इत्यत्र अस्मिन् उदाहरणे शुभं यका इत्युदाहरणे तत्र स्त्री प्रत्ययस्थ आकारस्य अभावात् अत्रापि अस्मिन् प्रत्युदाहरणे इत्थविकल्पः न भवति, नित्यमित्वं भवति प्रत्ययस्थात् इति सूत्रेण। तेन शुभं इका इति रूपं, शुभं इका इति प्रातिपदिकं। तस्मात् सुप्रत्यये ऋत्वे विसर्गे शुभं इका इति भवति। एवम् इत्थं भवति चेत् एवं शुभं इका इति प्रातिपदिकं, तस्मात् सुप्रत्यये तस्य लोपे शुभं इका इति एतत् सूत्रम्। इदानीम् एतस्य सूत्रस्य विवरणम् अत्र समाप्तं। किमस्ति एतत् सूत्रम्? उदीचा मातः स्थाने यकपूर्वायाः इति सूत्रस्य विवरणम् अत्र सम्पन्नम्। अग्रे गच्छामः। अग्रिमम् एकं वार्तिकम् अस्ति एतस्मिन् सन्दर्भे। धात्वन्त यकोस्तु नित्यम् इति अस्ति। तत्र एकं वैशिष्ट्यं तत्र दर्शयति। तत्र एवमस्ति, य क पूर्वायाः इति पूर्वमुक्तमस्ति। तर्हि तस्य यकयोः विषये किञ्चित् वार्तिककारस्य मतं किञ्चित् भिन्नमस्ति। सः वार्तिककारस्य कथनमस्ति, यकोः इत्युक्ते यश्च कश्चेति विग्रहः धात्वन्त यकार ककारयोः उपरि विद्यमानस्य अकारस्य नित्यमित्वं न तु विकल्प इत्यर्थः। अर्थात् धातोः अन्ते यदि यकारः भवति अथवा ककारः भवति, तयोः अनन्तरं
यः आकारः तस्य स्थाने यः अकारः भवति तस्य विकल्पेन इत्थं न भवति, न तु विकल्पः इत्यर्थः। तत्र नित्यं भवति, कारणं तस्य यकारः धातोः यकारः अस्ति वा उपपद वा इति द्रष्टव्यं भवति। यदि धातोः यकारः अस्ति तर्हि तत्र किं न भवति, धातोः धात्वन्तमस्ति। उदाहरणेन स्पष्टं भवति, उदाहरणेन वयं तत् स्पष्टं कुर्मः। धात्वन्तयोः, धात्वन्तयक, धातोः अन्ते यः यकारः भवति अथवा ककारः भवति तस्मात् परं यः अकारः भवति तस्य अकारस्य किं न भवति, तत्र विकल्पः न भवति। पश्यामः वयम् उदाहरणेन तत् पश्यामः। सुनयः, शोभनः, एतत् सर्वं मनोरमायाम् अस्ति। सुशोभनः नयः यस्याः सा इत्यर्थे तत्र सुनया इति शब्दः, सुनया इति शब्दः तत्र कथं भवति, सुनया इति शब्दः तत्र नीयते कार्यं, तत्र नयः इति शब्दः निष्पद्यते। प्रथमं नयः इति शब्दः नीञ्प्रापणे इति धातोः, नीञ्प्रापणे इति धातोः तत्र अयं शब्दः निष्पन्नः भवति। तत्र नी इति शब्दः, नी इति धातु, नी इति धातोः तत्र किं भवति, सार्वधातुक अर्थधातुक नी अनन्तरं तत्र कः आदेशः भवति, अय इति, नयः इति अच् प्रत्ययः भवति, अच् प्रत्ययः एरच्। न तत्र तत्र तस्मिन् अस्ति वा न वा इति संशयः, तत् तर्कसङ्गतं नास्ति इति नन्दिग्रहिपचादिभ्यो इति तद् तत्र किञ्चित् मम पुरतः यत् विवरणमस्ति तत्र तस्मिन् विषये उक्तमस्ति, तत्र द्रष्टव्यमस्ति। तत्र तत् चिन्त्यम् इति अस्ति। बालमनोरमायाम् अस्ति पचाद्यच्युति। परन्तु अत्र मम हस्ते यद् विवरणमस्ति तत्र बालमनोरमायाम् अस्ति। पचाद्यच्युति अत्र अस्ति, तत् किञ्चित् तत्र संशयः, चिन्त्यमिति कश्चन विवरणकारः। एनिवे उभयतापि अच् भवत्येव, अच् भवत्येव, अच् प्रत्ययः एव अस्ति। तत् पचाद्यच् भवति वा एरच् भवति वा इति विषये तत्र काचित् चर्चा अस्ति। अस्तु नाम, तर्हि प्रक्रियां वयं पश्यामः एकवारं। तर्हि एकवारं वदन्तु किमस्ति, नी धातु, नी इति भवति नीञ्प्रापणे, तस्मात् अच् भवति नी, तर्हि तत्र सार्वधातुक पुनः, तर्हि ने इति भवति, आ इति भवति, तस्मात् किं भवति, नय इति शब्दे चोयवायः नय इति भवति। शोभनं नय इत्यर्थे सुनय इति शब्दः भवति, समासः भवति तत्र। शोभनं, शोभनः नयः यस्याः इत्यर्थे शोभनः नयः यस्याः सा इति बहुव्रीहि समासः। तर्हि तत्र सुनय इति शब्दः भवति, तस्मात् स्त्रीलिङ्गविषयः, तस्मात् किं भवति, सुनया इति शब्दः भवति, सुनया इति शब्दः भवति। तर्हि अत्र सुनया इति शब्दः, तस्मात् स्वार्थे कप् प्रत्ययः, एतत् सर्वं यथा पूर्वं। तदनन्तरं पुनः केणः इति सूत्रेण तत्र किं भवति, ह्रस्वः भवति। तर्हि सुनयका इति शब्दः निष्पद्यते। अत्र पश्यतु, अत्र वार्तिकस्य प्रवृत्ति अत्र एवमस्ति। अत्र यः यकारः दृश्यते, अत्र सः यकारः कीदृशः यकारः,
सुनय धातोरेव इति अस्ति खलु, सुनय इति अस्ति, सुनय आ अनन्तरं का। अत्र पश्यतु, अत्र यकारः अस्ति, अकारात् पूर्वं यकारः अस्ति, अनन्तरं सः अकारः आतः स्थाने आगतः अकारः अपि अस्ति, ककारात् पूर्वत्वम् अपि अस्ति, परन्तु अत्र वार्तिककारः कीदृशस्य यकारस्य निषेधं करोति, धात्वन्त यकारस्य निषेधं करोति। अयं यकारः धातोः अन्ते अस्ति, नीञ धातु नी इति, तस्मात् अयादेशेन आगतः धात्वन्त यकारः अस्ति। धात्वन्त यकारः अस्ति इति कृत्वा तस्मात् परस्य अकारस्य किं न भवति, इत्त्वविकल्पः न भवति इति वार्तिककारस्य मतं। तदेव तत्र उक्तं, धात्वन्त यकोस्तु न, धात्वन्त यकोस्तु न। वार्तिकस्य अर्थं पश्यतु एकवारं, तत्र पश्यतु, तत्र धात्वन्त यकारककारयोः उपरि अनन्तरं विद्यमानस्य अकारस्य किम् उक्तवान्, नित्यम् इत्थम् उक्तवान्, वैकल्पिकं न, नित्यम् इत्थम् अनेन वार्तिकेन वदति। कारणं वार्तिकस्य प्रत्ययस्तात् कात् पूर्वस्य इति सूत्रेण न भवति। किमर्थम् इत्युक्ते तस्य उपरि बाधा अस्ति पूर्वसूत्रेण, उदीचा मातः इति सूत्रेण। तर्हि तस्य पुनः तस्य उदीचा मातः इति विकल्पस्य निषेधः क्रियते अत्र। तर्हि प्रथमं प्रत्ययस्तात् कात् पूर्वस्य इति नित्यमित्वं, तं बाधित्वा उदीचा मातः इति तत्र वैकल्पिकमित्वं, तं बाधित्वा अत्र अनेन वार्तिकेन नित्यम् इत्वं भवति। प्रतिप्रसवः इति उच्यते, विकल्पस्य विकल्पः, तर्हि प्रतिप्रसवः इति उच्यते। तत्र एवं तर्हि अत्र नित्यं नित्यमित्वं भवति। नित्यमित्वं भवति चेत् तत्र कथं रूपं भवति, तत्र नित्ययित्वे सति सुनयिका इति, सु एवं एवं भवति। तस्मात् सुप्रत्ययस्य लोपे सुनयिका इति रूपं भवति। इति एकम् उदाहरणं। तत्र यकारस्य उदाहरणं, ककारस्य उदाहरणाय तत्र किमस्ति, ककारस्य उदाहरणाय किमस्ति, सुपाकिका, सुपाकिका इति शब्दः। अस्तु, सुपाकिका इत्युक्ते किमस्ति, सुष्ठु शोभनः पाकः यस्याः सा, पचनम् इति धातोः तत्र किं भवति, पाक इति शब्दः निष्पद्यते। पाक, शोभनः पाकः यस्याः सा इति सुपाकिका इति। पाकः शब्दः पच धातु, पचनम् इति भावार्थे, पचनम् इति भावार्थे तत्र किं भवति, खञ् प्रत्ययः भवति। पच धातोः खञ् प्रत्ययः भावे, खञ् भावार्थे खञ् प्रत्ययः भवति, उपधा वृद्धिः भवति। तर्हि तत्र पाक, पाच, पाच इति भवति। चजोः कुखिण्यतोः इति सूत्रेण चकारस्य कुत्वं भवति, पाक इति शब्दः कृतन्तप्रकरणे अस्माभिः पठितः। अभवत् खलु एतत् सर्वं? न अभवत् वा? जातमस्ति। जातमस्ति। पच धातु, पच धातोः खञ् प्रत्ययः, खञ् प्रत्ययः भवति। केवलं ये नवीनाः सन्ति तेषां कृते विवरणं करोमि। भवन्तः अपि अग्रे पठन्ति खञ् किमुक्तम्, उत्तरकृदन्ते आयाति एतत्। आयाति, रैट्, न आगतं, रैट्, एनिवे आं करिष्यामि। पच खञ् भवति, तर्हि किं भवति, खञ् नित् अस्ति, पच अ इति भवति, आदिवृद्धि भवति। आदिवृद्धि भवति चेत् तद्धिदेषु च पच किम् अदौपदायः, रैट्। किं भवति तर्हि, पाच,
पाच अ चचोः कु खिण्यतोः इति सूत्रेण कुत्वं भवति चचोः कु खिण्यतोः चकार जकारयोः कुत्वं भवति तर्हि किं भवति पा एवं शब्दः भवति पाक इति शब्दः भवति तस्मात् या शोभनः पाकः यस्याः इत्यर्थे तत्र कथं भवति सुपाक इति शब्दः टाप् प्रत्ययः स्त्रीलिङ्गे सुपाका इति शब्दः सुपाका इति शब्दः तस्मात् स्वार्थे कप्रत्ययः आकारस्य ह्रस्वः केणः इति सूत्रेण तर्हि सुपाक इति प्रातिपदिकं भवति अत्रापि एवमेव अत्रापि विषयः समानः तत्र किं भवति सु पा इति अस्ति अनन्तरं क अस्ति अनन्तरम् आ अस्ति अनन्तरं का अस्ति एवम् अस्ति अत्रापि पश्यतु अत्रापि सर्वनिमित्तानि सन्ति परन्तु अत्र ककारः यः अस्ति सः ककारः धात्वन्तककारः तेन अत्र आकारस्य स्थाने अकारः विकल्पेन न भवति विकल्पनिषेधः क्रियते अर्थात् अत्र नित्यम् इत्थं भवति अनेन वार्तिकेन तर्हि सुपाक अत्र पाक इति ककारः यक इति अस्ति खलु धात्वन्त यक धात्वन्ते अत्र ककारः अस्ति तर्हि धात्वन्तककारोत्तरस्य आतः स्थाने यः आकारः अस्ति तस्य इत्थनिषे विकल्पः नास्ति इत्यर्थः तत्र किं भवति तत्र नित्यम् इत्थं भवति अनेन वार्तिकेन तस्मात् किं भवति सु पा कि का इति तत्र रूपं भवति सुपाकिका इति रूपं भवति तत्र सुपाकिका इति भूत्वा तस्मात् सुप्रत्यये तत्र सुप्रत्ययस्य लोपे सुपाकिका इति रूपं भवति इति तत्र एतत् उदाहरणं तत्र एतत् सर्वम् अत्र मनोरमायां दत्तमस्ति भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति एतत् सर्वं तत्र अस्ति अत्र ककारस्य धात्वन्तः ततः परस्य न इत्थविकल्पः नित्यमित्थम् इति भावः एतावत् एतेन तत् सूत्रं सम्पूर्णम् इदानीं वयम् अग्रे गच्छामः तत्र अग्रिमं सूत्रमस्ति भस्त्रैषाजाज्ञाद्वा स्वा नञ् पूर्वाणामपि इति अग्रिमं सूत्रम् तत्र पश्यामः वयं प्रथमं पदच्छेदं पश्यामः तत्र भस्त्रैषा जाज्ञाद्वा स्वाः इति तत्र अस्ति नञ्युप् भस्त्रैषा इति अस्ति भस्त्र शब्दः तत्र नञ्पूर्वाणाम् इति विशेषणं के शब्दाः भस्त्रैषा इत्यत्र अस्ति भस्त्रा एषा अजा ज्ञा द्वा स्व एते शब्दाः तत्र भवन्ति भस्त्रैषाजाज्ञाद्वा स्वाः इति स्वा इति तत्र वस्तुतः प्रथमा बहुवचनम् अस्ति परन्तु षष्ठ्या विपरिणम्यते इति अस्ति षष्ठ्या विपरिणम्यते इति अस्ति स्वा इति वस्तुतः लुप्तषष्ठीकं पदमस्ति तेन तत्र भस्त्रा एषा अजा ज्ञा द्वा स्वा येषां षण्णाम् इति वस्त्रादीनाम् इति येषां षण्णाम् इति अर्थात् वस्त्रैषाजाज्ञाद्वा स्वानाम् इति विवक्षा अस्ति नञ्पूर्वाणाम्
भस्त्रेषाजाज्ञाद्वास्वानाम् इति तत्र विवक्षा। सूत्रे प्रथमा बहुवचने दत्तमस्ति, परन्तु तत्र किं करणीयं? षष्ठी बहुवचनेन तस्य विपरिणामः क्रियते, विवरणं। तेन कथं वक्तव्यं भवति अस्माभिः? भस्त्रैषाजाज्ञाद्वास्वानाम् इति तत्र प्रयोगः भवति। तदनन्तरं द्वितीयं पदमस्ति नञ्यपूर्वाणाम् इति अस्ति। नञ्यपूर्वाणाम् इति तत्र अस्ति। नञ्यपूर्वाणाम् इति नञ्यपूर्वक, नञ्यपूर्वक इति तत्र दत्तमस्ति। नञ्यपूर्वक कस्य? नञ्यपूर्वकाणाम् एतेषां, नञ्यपूर्वकाणाम् एतेषां। तत्र अयं विषयः एकवारं वयं पश्यामः। सूत्रसङ्ख्या 7347। अत्र विषयः अङ्गाधिकारः चलति, अङ्गस्य अधिकारः चलति। तदेकवारं भवन्तः स्मरन्तु। तत्र अङ्गाधिकारः इति अस्ति। तदेकवारम् इदानीम् अहं विवरणार्थं पुनः अपेक्षा अस्ति अस्माकं, तेन कारणेन अहम् अङ्गस्य इत्यधिकारे भवति इदं सूत्रम्। तत्र एवमस्ति विषयः। अत्र इदानीम् एकवारं पुनः पश्यामः। नञ्यपूर्वाणाम् अर्थात् नञ्यपूर्वाणाम् इत्युक्ते तत्र यदा भस्त्र इति शब्दः भवति, नञ्यपूर्वशब्दः इत्युक्ते अभस्त्र इति शब्दः, नञ्यपूर्व। एवं नञ्यपूर्वक अन्येषामपि यदा नञ्यपूर्वक भस्त्र इति एवमस्ति। तदनन्तरं नञ्यपूर्व भस्त्र एषा अजा अनन्तरं ज्ञा द्वा स्व। यदा तत्र उदाहरणानि यदा भवति तदा वयं सम्यक् तत्र द्रष्टुं शक्नुमः। निर्भस्त्रका तत्र नै तत्र एते सर्वे शब्दाः भवन्ति तत्र, तदा वयं पश्यामः। अजका अनन्तरम् इचिका इति तत्र भस्त्रा एषा अजा ज्ञा द्वा स्व एतेषां किं भवति? तत्र अनुकरणमस्ति, द्वन्द्वसमासः। तर्हि तत्र पुनः तत्र किं नञ्यपूर्वाणाम् इति तस्य विशेषणं। तत्र पुनः किं पुनः अग्रे किमस्ति? नञ्यपूर्वाणामपि तत्र किं भवति? इत्वं न भवति। तत्र पूर्वतनसूत्रस्य अनुवृत्तिः अस्ति। अत्र इत् इति अनुवर्तते, प्रत्ययस्तात् कात् पूर्वस्य इत् इति। उदीचाम् आतः इति सूत्रात् उदीचाम् इति अनुवर्तते, आतः इति अनुवर्तते, अतः इति अनुवर्तते, स्थाने इति अनुवर्तते। तत् सर्वं पूर्वसूत्रात्, उदीचाम् आतः इति सूत्रात्। तर्हि एतावत् तत्र अनुवृत्तिः अस्ति। येषाम् आतः स्थाने यः अकारः तस्य इत्त्वं न भवति उदीचाम् आचार्याणां मतेन इति काशिकाकारः। परन्तु वयं पूर्वं ह्यः चर्चां कृतवन्तः। उदीचां शब्दस्य तत्र वैकल्पिकः अर्थः स्वीकरणीयः इति अस्माकम् अर्थः एवमस्ति। तत्र एवं तस्य विवरणम् अस्ति। अत्रापि वयं पश्यामः इदानीम् एकै तत्र सिद्धान्तकौमुद्यामपि वयं तत्र पश्यामः। तत्र विवरणं सिद्धान्तकौमुदी अनुसारं वयम् अग्रे नयामः। तत्र स्व इत्यन्तं स्वेत्यन्तं लुप्तषष्ठीकं पदम् इति तत्र उक्तं। तदेव अहं प्रथमं विवरणं कृतवान्। तत्र किमस्ति? तत्र स्व इति अस्ति खलु, तत्र लुप्तषष्ठीकम् अस्ति इत्युक्ते तत्र एवम् अर्थः स्वीकरणीयः इति। कथम् अर्थः स्वीकरणीयः इति? भस्त्रैषाजाज्ञास्वानाम् इति अर्थः स्वीकरणीयः इति लुप्तषष्ठीकम् इति उक्तं। स्व इति अन्तं लुप्तषष्ठीकं पदम्। येषाम् अतः इत्वा स्यात् इति अस्ति। इत्वा स्यात् इति अस्ति। तत्र नञ्यपूर्वाणाम् अपि इति उक्तमस्ति। नञ्यपूर्वाणाम् अपि इति विषयः। अर्थात् एतेषां शब्दानां
तत्र विषयः इत् विकल्प वैकल्पिकं भवति। अनन्तरम् एतेषां शब्दानां पूर्वं यदि नञ्यसमासः भवति, तत्र नञ्यसमासः भवति, यदा भस्त्र निर्भस अभस्त्र इति वा भवतु, अथवा द्वगा अद्वगा इति भवतु, नञ्यपूर्वत्वम् अपि भवति। नञ्यपूर्वत्वं भवति चेत् तत्रापि किं भवति इति इत्तु विकल्पः भवति इति। उदीचाम् इत्यस्य विकल्पः अर्थः स्वीकरणीयः। इदानीम् अस्माकं प्रथमचर्चाविषयः। अस्मिन् सूत्रे चर्चाः किञ्चित् सन्ति। तत्र प्रथमचर्चा अस्ति, तत्र पश्यतु, अहम् एतद् उक्तवान्, एतस्य अयं विषयः अङ्गस्य इत्यधिकारे अस्ति, अङ्गाधिकारे भवति। अङ्गाधिकारे यदि विधिः भवति चेत्, अङ्गाधिकारः भवति चेत् पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषा अस्ति। पदाधिकारे अङ्गाधिकारे च यः विधिः भवति सः विधिः तस्यापि भवति तदन्तस्यापि भवति इति नियमः, परिभाषा अस्ति। तत्र यदि नञ्यपूर्वविधि इति उक्ते अर्थात् समासः भवति खलु, अभस्त्रका इति भवति, तर्हि भस्त्रशब्दस्यापि इत्वविकल्पः भवति। भस्त्रशब्दः यस्य अन्ते अस्ति तस्यापि विकल्पविधिः भवति। परिभाषया प्राप्नोति, परिभाषा अस्ति तत्र। का परिभाषा? पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषा। ये नवीनाः छात्राः परिभाषेन तु शेखरं न पठितवन्तः ते जानन्तु। ये कृत आचार्याः तेषां तु समस्या नास्ति, ते जानन्ति। सिद्धान्तकौमुदी अपि आरम्भे पठितवन्तः, ते अपि जानीयुः। कारणं लघुसिद्धान्त वैयाकरणसिद्धान्तकौमुद्यामपि आरम्भप्रकरणेषु एषा परिभाषा आगता अस्ति। पदाङ्गाधिकारे तस्य च तदन्तस्य च। तर्हि तस्याः परिभाषायाः तां परिभाषाम् आश्रित्य अत्र नञ्यपूर्वस्यापि विधिः भवत्येव। तर्हि पुनः विशेषेण सूत्रे नञ्यपूर्वाणाम् इति ग्रहणं किमर्थम् इति प्रश्नः। अर्थात् पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषया एव अभस्त्रका इत्यादिषु तत्र इत्वविकल्पे प्राप्ते पुनः सूत्रे नञ्यपूर्वाणाम् इति ग्रहणं किमर्थम् इति प्रथमः प्रश्नः। तदेव तस्य विवरणम् आचार्यः तदेव अत्र सूत्रे एतद् एवं विवरणं दत्तमस्ति। पश्यतु, एतद् वाक्यं पठामः। तदन्तविधिना एव तत्र सिद्धे नञ्यपूर्वाणामपि इति स्पष्टार्थम् इति। केवलं स्पष्टतायै तत्र अयं विषयः स्पष्टतायै दत्ता अस्ति। अर्थात् अन्यथा तदन्तविधिना एव अयं विषयः प्राप्तः अस्ति। तत्र तदन्तविधिना एव अयं विषयः तत्र प्राप्तः भवति। तथापि अत्र अङ्गाधिकारः अस्ति इति कृत्वा पदाङ्गाधिकारे तस्य च तदन्तस्य च इति तत्र तेनैव तत्र प्राप्ते सति सिद्धे सति पुनरारम्भः, सिद्धे सत्यारम्भः, पुनः आरम्भः। अत्र सिद्धे सत्यारम्भः कुत्रचित् नियमः भवति, अत्र तु स्पष्टार्थम् इति उक्तं, स्पष्टतायै इति उक्तं। तत्र स्पष्टतायै इति तत्र नञ्यपूर्वाणाम् इति ग्रहणं, नञ्यपूर्वाणामपि इति ग्रहणं तत्र किं भवति? स्पष्टबोधार्थम् इति आचार्यस्य मतम् इति प्रथमः विषयः। तस्य च पदाङ्गाधिकारे इति तदन्तविधिना एव सिद्धे नञ्यपूर्वाणामपि इति स्पष्टार्थम् इति तत्र
तद नञ्यपूर्वाणाम् इति ग्रहणं किमर्थम् इति तस्मिन् विषये उक्तम्। अग्रिमः विषयः तत्र चर्चितः अस्ति भस्त्राग्रहणम् उपसर्जनार्थम् इति अस्ति। तत्र एवमस्ति भस्त्र इति शब्दः वयं जानीमः यदा बहुव्रीहि समासः भवति तत्र किं भवति बहुव्रीहि समासः भवति चेत् शब्दः शब्दानाम् उपसर्जनत्वं भवति गौणत्वं भवति यदा वयं जानीमः न यदा बहुव्रीहि समासः भवति चेत् अन्यपदार्थप्रधानः भवति खलु बहुव्रीहि समासः तेन कारणेन तत्र स्वीयपदानि गौणानि भवन्ति तस्य अर्थः गौणः भवति अर्थात् गौणत्वम् उपसर्जनम् इति उच्यते उपसर्जनं भवति उपसर्जनं भवति इति यदा पीताम्बरः इति वयं पश्यामः पीतम् अम्बरं यस्य सः पीताम्बरः तत्र पीतम् अम्बरम् इति विषयः एव नास्ति तद् उपसर्जनमस्ति गौणमस्ति कृष्णः इत्यर्थः तर्हि उपसर्जनम् इति शब्दस्य सः अर्थः गौणः एकया दृष्ट्या गौणः इति वयम् इदानीम् अत्र भस्त्र इति शब्दस्य ग्रहणं कृतमस्ति भस्त्र इति शब्दः कीदृशः अस्ति अयं शब्दः यदि समासे भवति चेत् भाषितपुंस्कं भवति अनन्तरं यदि केवलं भस्त्र इति शब्दः भवति चेत् अभाषितपुंस्कम् अस्ति भाषितपुंस्कं नाम किं भवति तत्र त्रिषु लिङ्गेषु अपि तत्र अभाषितपुंस्कम् इति त्रिषु लिङ्गेषु अपि तत्र प्रयोगः भाषितपुंस्कम् इति पुल्लिङ्गे तर्हि अत्र केवलं भस्त्र इति शब्दस्य ग्रहणं वस्तुतः आवश्यकता नास्ति अयं शब्दः अभाषितपुंस्कः शब्दः भस्त्र इति शब्दः अभाषितपुंस्कः शब्दः अस्ति अग्रिमं सूत्रमस्ति कीदृशं सूत्रमस्ति अग्रिमम् अभाषितपुंस्काश्च इति एकं सूत्रमस्ति अभाषितपुंस्काश्च इति सूत्रेण भस्त्र इत्यस्य इत्वविकल्पं प्राप्नोति भाषितपुंस्कविषये वयं समासे पठितवन्तः तत्र भस्त्र इति शब्दः अभाषितपुंस्कः शब्दः तस्य इत्वविकल्पः अग्रिमसूत्रेण लभ्यते अग्रिमं सूत्रं किमस्ति अभाषितपुंस्काश्च इति सूत्रमस्ति अभाषितपुंस्कशब्देभ्यः ये आतः स्थाने यः अकारः भवति तस्य इकारादेशः इति अस्ति तर्हि भस्त्राग्रहणम् अत्र अस्मिन् सूत्रे आवश्यकता एव नास्ति कारणं सः शब्दः कीदृशः अभाषितपुंस्कः शब्दः अभाषितपुंस्कशब्दस्य अभाषितपुंस्कात् इति अग्रिमसूत्रेण अकारस्य इत्वविकल्पे प्राप्ते सति पुनः अस्मिन् सूत्रे भस्त्र शब्दस्य ग्रहणं किमर्थम् इति प्रश्नः तस्य उत्तरमस्ति एतद् वाक्यं भस्त्राग्रहणम् उपसर्जनार्थम् इति भस्त्राग्रहणम् उपसर्जनार्थम् अस्मिन् सूत्रे भस्त्राग्रहणम् उपसर्जन भस्त्र शब्दस्यापि अयं विधिः भवति इति दर्शयितुम् तेन किं भवति तेन कः लाभः इत्युक्ते तत्र किं भवति एतेन यत्र भस्त्र शब्दः भाषितपुंस्कः भवति उपसर्जनं भवति चेत् तत्र किं भवति उपसर्जनं भवति चेत् सामान्यतः अयं विधिः उपसर्जने न भवति तर्हि तत्र किम् अस्ति आचार्यस्य मतम् उपसर्जनार्थम् इति क्योंकि यत्र तत् यदा उपसर्जनं भवति सामान्यतः
संज्ञोपसर्जन तस्मिन् विषये विवरणं करिष्यामि यदा तस्य उदाहरणं यदा चर्चायां भवति तदा अहं तस्मिन् विषये विवरणं करिष्यामि। अनुपसर्जनस्य भस्त्रा इति शब्दस्य तत्र केन सूत्रेण भवति अभाषितपुंस्कात् इति भवति। तर्हि उपसर्जनं समासे उपसर्जनं भवति। उपसर्जनस्य भस्त्रा शब्दस्य उपसर्जनत्वं यदा प्राप्नोति तादृशस्य भस्त्रा शब्दस्य इत्वविकल्पः भवेत् इति दर्शयितुं तत्र भस्त्राग्रहणम् उपसर्जनार्थम् इति। एतस्मिन् विषये किञ्चित् इतोपि विवरणम् अहं करिष्यामि। तद् यदा निर्भस्त्रिका इत्यादि उदाहरणानां वयम् अत्र एतस्य उदाहरणानां चर्चा भवति तस्मिन् सन्दर्भे अहम् एतस्मिन् विषये इतोपि किञ्चित् विवरणं करिष्यामि। तर्हि अत्र विवरणत्रयं जातम्। अयं शब्दः वस्त्रैषाजाज्ञा स्वा इति शब्दः षष्ट्यन्तशब्दः। वस्त्रैषाजाज्ञा स्वानाम् इति करणीयम्। पदाङ्गाधिकारे तस्य च तदन्तस्य च इति तदन्तविधिनैव सिद्धे नञ्पूर्वाणाम् अपि इति ग्रहणं स्पष्टतायै स्पष्टबोधनाय अभाषितपुंस्कात् इति अग्रिमसूत्रेणैव भस्त्रा शब्दस्य वैकल्पिके इत्वे प्राप्ते पुनः अत्र ग्रहणम् उपसर्जनस्य भस्त्र शब्दस्यापि अयम् इत्वविकल्पः भवति इति दर्शयितुम् इति एतावत् उक्त्वा अद्य वयम् अत्र तिष्ठामः। एतस्य अग्रिमविवरणं वयम् इदानीम् अस्माकम् अग्रिमे वर्गे वयं कुर्मः। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।